This is to be started. Yes, Yes, Prabhuji. Prabhuji. Thank you. Hare Krishna. We are learning Srimad Bhagavatam, important verses from various cantos. We have learned up to 10th canto, 11th canto. We are learning currently. Today we will learn from 11.2.42 onwards. All of you repeat after me. Bhaktihi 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 para isha Paraisha Parayisha Anubhavaha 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 Viraktihi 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 Anyatra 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 Cha Yeshaha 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 Rikaha Trikaha Trikaha Ekakalaha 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 Prapadyamanasya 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 Yatha Yatha Nataha Ashnataha Taha Yuhu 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 Tushtihi Dushtihi Pushtihi Pushtihi Shut Apayaha Shud Apayaha Apayaha Anughasam. Asam Anughasam Let us see the meaning. Translation. Devotion, direct experience of the Supreme Lord, and a detachment from other things. These three occur simultaneously for one who has taken shelter of the Supreme Personality of Godhead. In the same way that pleasure, nourishment, and relief from hunger come simultaneously and increasingly with each bite of food for a person engaged in eating. Very beautiful shloka with meaning. So let us learn it line by line in the prose mode. Bhakti pareshanubhavo viraktihi. Bhakti Pareshanubhavo Viraktihi Bhakti pareshanubhavo viraktihi. Bhakti Pareshanubhavo Viraktihi Anyatra chaisha trika ekakalaha. Anyatra Chaisha Trika Ekakalaha Anyatra chaisha trika ekakalaha. Anyatra Chaisha Trika Ekakalaha Prapadyamanasya yathanatha syuhu. Prapadyamanasya Yathasanasyuhu I made a small mistake there. Yathashnatas yuhu. Yathasanasyuhu One more time. Prapadyamanasya yatashnatas Prapadyamanasya Yathasanasyuhu Tushti pushti shudapayonughasam. Tushti Pushti Pushti Payonugasam Tushti pushti shudapayonughasam. Tushti Pushti Pushti Shudapayonugasam अभी दो लाइन एक साथ. भक्ति परेशानुभवो विरक्तिः अन्यत्र चैष त्रिक एककालः.
భక్తి పరేషానుభవో విరక్తి అన్యత్ర చైష ఏకకాలః. One more time. Bhakti pareshanubhavo viraktihi anyatra chaishatrika ekakalaha. భక్తి పరేషానుభవో విరక్తి అన్యత్ర చైష ఏకకాలః. ప్రపద్యమానస్య యథాశ్నతస్యుః తుష్టి పుష్టి క్షుదపాయోనుఘాసం. ప్రపద్యమానస్య యథాశ్నతస్యుః తుష్టి పుష్టి క్షుదపాయోనుఘాసం. ప్రపద్యమానస్య యథాశ్నతస్యుః తుష్టి పుష్టి క్షుదపాయోనుఘాసం. ఫుల్ శ్లోక. భక్తి పరేషానుభవో విరక్తిః అన్యత్ర చైషత్రిక ఏకకాలః ప్రపద్యమానస్య యథాశ్నతస్యుః తుష్టి పుష్టి క్షుదపాయోనుఘాసం. భక్తి పరేషానుభవో విరక్తిః అన్యత్ర చైషత్రిక ఏకకాలః ప్రపద్యమానస్య యథాశ్నతస్యుః తుష్టి పుష్టి క్షుదపాయోనుఘాసం. One more time. Bhakti pareshanubhavo viraktiః అన్యత్ర చైషత్రిక ఏకకాలః ప్రపద్యమానస్య యథాశ్నతస్యుః తుష్టి పుష్టి క్షుదపాయోనుఘాసం. భక్తి పరేషానుభవో విరక్తిః అన్యత్ర చైషత్రిక ఏకకాలః ప్రపద్యమానస్య యథాశ్నతస్యుః క్షుదపాయోనుఘాసం. Let us learn in the tune line by line. त्रिष्टुप छंदस में भक्ति परेशानुभवो विरक्तिः भक्ति परेशानुभवो विरक्तिः अन्यत्र चैषत्रिक एककालः अन्यत्र चैषत्रिक एककालः प्रपद्यमानस्य यथाश्नतस्युः प्रपद्यमानस्य यथाश्नतस्युः तुष्टि पुष्टि क्षुदपायोनुघासं. तुष्टि पुष्टि क्षुदपायोनुघासं. Two lines together. Bhakti pareshanubhavo viraktiः अन्यत्र चैषत्रिक एककालः भक्ति परेशानुभवो विरक्तिः अन्यत्र चैषत्रिक एककालः परेशानुभवो विरक्तिः
अन्यत्र चैष त्रिक एककालः भक्ति परेशानुभवो विरक्तिः अन्यत्र चैष त्रिग एककालः प्रपद्यमानस्य यथाश्नतः स्युः तुष्टिपुष्टिक्षुदपायोऽनुघासम् प्रपद्यमानस्य यथा स्नतः पुष्टिक्षुदपायोऽनुघासम् प्रपद्यमानस्य यथाश्नतः स्युः तुष्टिपुष्टिक्षुदपायोऽनुघासम् प्रपद्यमानस्य यथा स्नतः पुष्टिपुष्टिक्षुदपायोऽनुघासम् पूरा श्लोक भक्ति परेशानुभवो विरक्तिः अन्यत्र चैष त्रिक एककालः प्रपद्यमानस्य यथाश्नतः स्युः तुष्टिपुष्टिक्षुदपायोऽनुघासम् भक्तिपरेशानुभवो विरक्तिः अन्यत्र चैष त्रिग एककालः प्रपद्यमानस्य यथा स्नतः पुष्टिपुष्टिक्षुदपायोऽनुघासम्। अगला श्लोक लेंगे. We have completed twice, no? No, Prabhuji. No, Prabhuji, only once we did. भक्ति परेशानुभवो विरक्तिः अन्यत्र चैष त्रिक एककालः प्रपद्यमानस्य यथाश्नतः स्युः तुष्टिपुष्टिक्षुदपायोऽनुघासम् भक्तिपरेशानुभवो विरक्तिः अन्यत्र चैष त्रिग एककालः प्रपद्यमानस्य यथा स्नतः पुष्टिपुष्टिक्षुदपायोऽनुघासम्। श्री हविरुवाच सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवति आत्मनि येषः भागवत उत्तमः. मीनिंग देखेंगे. श्री हवीर सेड, one of the rishis, the most advanced devotee sees within everything the soul of all souls, the Supreme Personality of Godhead Sri Krishna. Consequently, he sees everything in relation to the Supreme Lord and understands that everything that exists is eternally situated within the Lord. Let us learn line by line in the prose mode. Shri Havir Uvacha. Sarva Bhuteshu Yap Pashed Bhagavad Bhavam Atmanaha Bhutani Bhagavatyatmani Yesha Bhagavadottamaha
एष भागवतोत्तमः। दो लाइन एक साथ। सर्वभूतेषु यः पश्येद् भगवद्भावम् आत्मनः सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः। भूतानि भगवत्यात्मनि एष भागवतोत्तमः। पूरा श्लोक। सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः। सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः। Back to Anushtup Chandas. सर्वभूतेषु यः पश्येद् सर्वभूतेषु यः पश्येद् भगवद्भावम् आत्मनः भगवद्भावम् आत्मनः भूतानि भगवत्यात्मनि भूतानि भगवत्यात्मनि एष भागवतोत्तमः। एष भागवतोत्तमः। दो लाइन एक साथ। सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः। भूतानि भगवत्यात्मनि एष भागवतोत्तमः। पूरा श्लोक। श्रीहविरुवाच सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः। One more time. सर्वभूतेषु यः पश्येत् भगवद्भावमात्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः। अगला श्लोक लेंगे।
11.2.46. Ishware. No, wait. Tat adhineshu అధీనేషు balisheshu బాలిషేషు dvishatsu ద్విషత్సు cha చ prema ప్రేమ maitri మైత్రి krupa కృపా upekshaः ఉపేక్షాః यः యః करोति కరోతి सः సః मध्यमः. మధ్యమః Translation देखेंगे. An ignorant or second class devotee called Madhyama Adhikari offers his love to the Supreme Personality of Godhead, is a sincere friend to all the devotees of the Lord, shows mercy to ignorant people who are innocent, and disregards those who are envious of the Supreme Personality of Godhead. Another beautiful verse. Let us learn line by line. Ishvare tad adhineshu ఈశ్వరే అధీనేషు balisheshu dvishatsu cha బాలిషేషు prema maitri krupopekshaः yak karoti samadhyamah. दो लाइन एक साथ. ईश्वरे तत् अधीनेषु बालिशेषु द्विषत्सु च ఈశ్వరే అధీనేషు బాలిషేషు ద్విషత్సు చ प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः. ప్రేమ మైత్రీ కృపోపేక్షః యః కరోతి స మధ్యమః. पूरा श्लोक. ईश्वरे तत् अधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः. ఈశ్వరే అధీనేషు బాలిషేషు ద్విషత్సు చ ప్రేమ మైత్రీ కృపోపేక్షాః కరోతి స మధ్యమః. This is also in the normal tune of Bhagavad Gita. Ishvare tat adhineshu ఈశ్వరే తదధీనేషు Ishvare tat adhineshu ఈశ్వరే తదధీనేషు balisheshu dvishatsu cha బాలిషేషు ద్విషత్సు చ balisheshu dvishatsu cha బాలిషేషు ద్విషత్సు చ प्रेम मैत्री कृपोपेक्षाः ప్రేమ మైత్రీ కృపోపేక్షాః प्रेम मैत्री कृपोपेक्षाः ప్రేమ మైత్రీ కృపోపేక్షాః यः करोति स मध्यमः. యః కరోతి స మధ్యమః यः करोति स मध्यमः. యః కరోతి స మధ్యమః. दो लाइन एक साथ. ईश्वरे तत् अधीनेषु
बालिशेषु द्विषत्सु च ईश्वरे ईश्वरे तदधीनेषु तदधीनेषु बालिशेषु बालिकेषु द्विषत्सु च ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च ईश्वरे ईश्वरे तदधीनेषु तदधीनेषु बालिशेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः प्रेम प्रेम मैत्री कृपोपेक्षाः कृपोपेक्षाः करोति स मध्यमः प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः प्रेम मैत्री कृपोपेक्षाः करोति स मध्यमः प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः प्रेम प्रेम मैत्री कृपोपेक्षाः कृपोपेक्षाः करोति स मध्यमः ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः ईश्वरे तदधीनेषु बालिकेषु द्विषत्सु च मैत्री यः करोति करोति स मध्यमः ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षाः करोति स मध्यमः आज सीखा हुआ श्लोक एक बार रिवीजन होगा मेरे से, ध्यान से सुनना। 11.2.42 भक्ति परेशानुभवो विरक्तिः अन्यत्र चैष त्रिक एककालः प्रपद्यमानस्य यथा स्नतस्युः तुष्टि पुष्टि क्षुधा तुष्टि पुष्टि क्षुधपायोनुघासम् 11.2.45 श्रीहविरुवाच सर्वभूतेषु यः पश्येत् भगवद्भावमात्मनः भूतानि भगवत्यात्मनि येष भागवतोत्तमः 11.2.46 ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षाः यः करोति स मध्यमः। All of you repeat after me. Hare Krishna, Hare Krishna, हरे कृष्णा हरे कृष्णा Krishna Krishna, Hare Hare, कृष्ण कृष्णा हरे हरे Hare Rama, Hare Rama, हरे रामा हरे रामा Rama Rama, Hare Hare. राम राम